व्याख्या मुद्राम करस्वर सिजय पुस्तकम शंख चक्रे बिभ्रत भिन्न स्फटिक रुचिरे पुंडरीके निषण अम्लान श्री रमृत विशदेरन सुभि प्लावयन मा आविर्भूया दरग महिमा मान सेवा गतिश कृष्णाय वासुदेवाय हरे परमात्मने प्रणत क्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम इति आमुख पटले संबद्धाः समेपि विद्वांसः समेपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम इति आमुख पटलस्य संस्थापकः प्रबंधकश्च डॉक्टर राजू कुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। अत्र विधि शब्द यह प्रयुक्त वर्तते न पदान द्विर्वचन वरे अलोप स्वर सवर्णानुस्वार दीर्घजश्चर विधिषु इत्यत्र विधि शब्द यह वर्तते तत्र यह की प्रत्यय संजाता स कस्मिन् अर्थे वर्तते। कर्मणि वर्तते विधीयते यह सह विधि अथवा विधानम विधि ही अत्र भावे की प्रत्यय वर्तते कीदृशी स्थिति वर्तते। एतस्मिन् प्रसंगे भाष्यकारः पूर्वं कर्म साधनस्य विधि शब्दस्य उपादाने एतदेवं स्यात् एवं रूपेण तत्र विचारं प्रस्तुतवान्। अत्र कर्म साधन विधि शब्दस्य प्रयोगः तत्र सिद्धांततया पूर्वं स्वीकृतम् आसीत्, किन्तु यदा कर्म साधनः विधि शब्दः अत्र स्वीक्रियते तर्हि अन्यत्र कुत्रापि दोषः भवितुम् अर्हति। चेत् भाव साधन विधि शब्दः उपादीयते तदा पि दोषः भवति। यदा अत्र भाव साधने विधि शब्द शब्दे स्वीकारे ब्रह्मबन्ध्वा ब्रह्मबन्ध्वै अत्र धकारस्य जस्त्वं प्राप्नोति। कथं भवति जस्त्वं अत्र तावत् विचारणीयं वर्तते। ब्रह्मबन्धु शब्दात् अत्र ऊ प्रत्ययः तत्र बन्धु तत्र धू घटकः उकारः ऊ घटकः उकारः उभयोः तत्र वृद्धि रूप एकादेशः भवति। तो आदिवत् भावेन यदा ऊ ग्रहणं क्रियते तदा तस्मिन् परे स्वादिश्वरो नाम स्थाने ब्रह्मबन्ध इति भागस्य पदसंज्ञा भवति। पदन्त तत्र पदान्ते विद्यमानः यः जश् धकारः तस्य जस्त्वं भवति इति तत्र विचारः। किन्तु यदा भावसाधनः क्रियते तो भावसाधने तत्र पदचरमावय द्विर्वचनादिकर्म विधाने इत्यर्थः तस्य स्यात्। तत्र चरमावयत्वेन सिद्धकर्म के विधाने एवं रूपेण अत्र तत्र किं स्यात् अत्र तो अत्र भावसाधने तत्र महसंज्ञा अत्र स्यात् महसंज्ञायाः सत्त्वात् अत्र पदत्वाभावात् जस्त्वं न स्यात्। एवं रूपेण तत्र विचारः वर्तते महसंज्ञां प्रति एकादेशस्थानिवत्वात् उकारान्तत्वमेव एतस्यात् भिन्नावधिकत्वात् भवपदसंज्ञयोः अत्र यद्यपि बाध्यबाधका भावः नास्ति यतोहि तस्य तेषां स्वरूपं भिन्नं भिन्नं वर्तते। यकारादि अजादि प्रत्यये परे तत्र भसंज्ञा भवति तद्भिन्नेषु प्रत्ययेषु परेषु स्वादिषु तत्र पदसंज्ञा भवति। एवं रूपेण बाध्यबाधक भावः तत्र नास्ति यतोहि तत्र उत्सर्गापवाद भाव तत्र वर्तते। तो एवं अत्र विचार प्रकटित यत् भाव साधने स्वीकारे ब्रह्मबन्ध्वा ब्रह्मबन्ध्व इत्यत्र दोषः आयाति। अत्र सिद्धांत एक एकदेशी तत्र समाधात अस्ति। पुनः किंचित भाव साधन से विधि शब्द से उपादाने सति इष्टम संग्रहितम आहुषित दोषांतमेव। अर्थात भाव साधन विधि शब्द यदा स्वीक्रियते तदा ब्रह्मबन्ध्वा ब्रह्मबन्ध्वै इत्र दोषः दत्तः थकारः जस्त्वं स्यात्।
तत्र प्रश्नः भवति भावसाधनस्य विधिशब्दस्य ग्रहणे एवं भूतं किञ्चित् तिष्ठं वर्तते यस्य संग्रहणं कर्तुं शक्यते अथवा एतत् स्वीकार्य सर्वत्र दोषः एव वर्तते इति प्रश्नः भाष्यकारः कथयति तत्र अस्ति इत्यः किमस्ति कानि सन्ति यानि सन्ति कौ अस्तः यौ अस्तः अत्र असधातोः षट्लकारे झी प्रत्यय सति अस अन्त इत्यवस्थायां अत्र शप प्रत्यय शपः श्लोक शपः लुक् सति अत्र अस्ति च प्रत्यय सूत्रेण अस घटकस्य अकारस्य लोपे सन्ति इति रूपं भवति तत्रापि तथैव स्थितिः वर्तते तत्रापि तत्र तस् प्रत्यय कृते सति अत्र अस्ति च प्रत्यय सूत्रेण अत्र नहीं तत्र एवं तत्र कथयामि तत्र लोप विधायकं सूत्रं वर्तते तत्र भिन्नं सूत्रमस्ति इदं सूत्रं तत्र भिन्नं प्रवर्तते कथयामि तावत् अन्यथा साम्प्रतं विस्मरामि तत्सूत्रं वर्तते स्नसोरल्लोपः अनेन सूत्रेण तत्र लोपः भवति स्नसोरल्लोपः न तु अस्ति स्वीकृत्य तत्र तु ईडागमं करोति तत्र स्नसोरल्लोपः इति सूत्रेण लोपः भवति तेन सन्ति इति रूपं जायते स्तः इति रूपं जायते अत्र अकारलोपस्य तत्र यथा स्थानवद्भावः क्रियते तर्हि कानि सन्ति यानि सन्ति इत्यत्र अत्र यण् स्यात् कौ अस्तः यौ स्तः अत्र आवादेशः स्यात् तो यः असौ पदान्तः यकारः वकारः वा तस्य श्रवणं स्यात् किन्तु स न श्रूयते अनेन ग्रायते अत्र स्थानभावः न भवति अत्र भावसाधनस्य एतस्य अत्र स्थितिर्भवति किन्तु तत्र किमस्ति भावसाधने षडिकः इत्यस्य सिद्धिर्कथं स्यात् षडिकः वाचिकः षडिकश्चापि सिद्धो भवति षडिक इति शब्दोपि सिद्धं भवति कथं सिद्ध्यति अयं शब्दः तत्र षडङ्गुलि इति शब्दः वर्तते षडङ्गुलिप्रमाणम् अस्य इति षडिकः अत्र षडङ्गुलिप्रमाणम् अस्य इति विग्रहे बहुवचो मनुष्यनाम्ना ठच् इति सूत्रेण अत्र ठच् प्रत्ययः भवति ठ अवशिष्यते अनन्तरं तत्र ठाजादादूर्ध इति शब्देन तत्र केवलं तत्र अङ्गुलि इति शब्दस्य लोपे यस्य चकारस्य लोपे षस् इत्यवशिष्यते ठकारस्य तत्र इकादेशे कृते सति षडिकः तत्र भसंज्ञायां तत्र पदसंज्ञायां जातः षकारस्य जस्त्वे डकारः भवति तेन षडिकः इति रूपं भवति एवं रूपेण अत्र अन्तर्वर्ति विभक्तिमादाय अत्र पदत्वात् षडिकः इति रूपं जायते अत्र पदान्तया अविधानात् नास्ति स्थानिवत्त्वनिषेधः इत्यकारलोपः सन्भावात् अकारान्तस्य भवसंज्ञा स्यात् पदसंज्ञा तु अन्तर्वविभक्त्याश्रयप्रसरेण तेन षकारान्तस्य अत्र जस्त्वं भवति अत्र कर्मसाधनं साधना विधिशब्दस्याच्चेत् तर्हि शशः यः षकारः तस्य पदान्तत्वेन सिद्धे स्थानिवत्त्वनिषेधात् षकारान्तस्य भवसंज्ञा स्यात् तेन तुल्यावधिकतया भवसंज्ञया पदसंज्ञायाः एकाधिकारात् बाधनात् अत्र जस्त्वं न स्यात् अतः भावसाधनेनैव अत्र षडिकः इत्यस्यापि सिद्धिर्भवति किन्तु अग्रे प्रश्नः भवति वाचिकस्तु न सिद्ध्यति वाचिकशब्दः कथं सिद्ध्यति तत्र वाचिकशब्दः इत्यत्र वस्तुतः वाचिकशब्दः नास्ति तत्रापि यः शब्दः वर्तते सः भिन्नः कः शब्दः वागाशीरदत्तशब्दः तु वागाशीरदत्त इति शब्दादपि तस्मादेव
तत्र मनुष्यो बहुवचो मनुष्यादा मनुष्यनाम ठच इति सूत्र तत्रापि ठच प्रत्यय भवति। अथ च तत्र ठाजादा ठाजादा वा दूर्ध इत्यादि सूत्रेण अत्रापि केवलं वाग इति अवशिष्यते अन्य सर्वं लुप्यते। तेन वाग ठ इत्यवस्थायां अत्र आदिवृद्धौ सत्यां इकादेशे अत्र वाचिको इति रूपं भवति। अत्र भव संज्ञायां जातायां तत्र जस्तुं न भवति, तेन वाचिक इति रूपं सिद्ध्यति। अत्र चकारस्य पदान्तत्वात् कुत्व प्रसंगः, अत्र कुत्वं स्यात्। परन्तु कथम् एतस्य सिद्धिर्भवतु अर्हति वाचिक इत्यत्र? तत्र किं क्रियते अत्र? अत्र कर्म साधने एव एतस्य स्थितिर्भवतु अर्हति। अतः कर्म साधन अत्र विधि शब्द स्वीकरणीय। कर्म साधने तु अत्र न दोषा भवति, अर्थात अत्र स्वरूप सिद्ध्यति। तो अत्र भवतुनां तर्हि कर्म साधना विधि शब्द करणीय। तदा उच्यते यदि कर्म साधना से षडिका इति प्रयोग सिद्धिर् न भवति। अस्तु तर्हि भाव साधना चेत् भाव साधना विधि शब्द स्वीक्रियते, वाचिका न सिद्ध्यति। तो अनेन किम् आयत? एवं भूतः कश्चन स्वरूप विशेष श्रेणीय उभयो सिद्धि स्यात्। अतः भाष्यकार कथयति वाचिक षडिकौ न संवदेते, अर्थात केवलम एक पक्षेणे पक्षेणैव विधि शब्द कर्म साधना स्वीक्रियते चेत् तर्हि षडिकः न सिद्ध्यति। भाव साधना स्वीक्रियते चेत् तर्हि वाचिकः न सिद्ध्यति। तो अत्र कश्चन एवं भूतः यत्नः करणीयः यत्र उभयो सिद्धि स्यात्। कर्तव्यो अत्र यत्नः इति भाष्यकारः कथयति। अत्र कश्चन यत्न विशेषः आश्रणीयः येन उभयो समाधानं स्यात्। अत्र प्रदीपकारः एतस्मिन् विषये कथयति एकाक्षर पूर्व पदानाम उत्तर पद लोपो वक्तव्यः एव रूपेण कश्चन कार्तिक विशेषः वर्तते। तो तेन उत्तर पदस्य लोपे सति अत्र वाचिका सिद्धा भवति। षडिकस्तु ठाजावदिति लोपे यस्य इति सिद्धः, अतः अत्रापि न कश्चन दोषः। किन्तु अत्र प्रश्नः भवति ब्रह्मबन्ध्वा ब्रह्मबन्ध्वै इत्यस्य कथं सिद्धिः स्यात्? एतस्मिन् विषये समाधानं वदति भाष्यकारः उभयतः आश्रयणे नान्तादिवत्, अर्थात् ब्रह्मबन्धु इत्यत्र यदा उङ् प्रत्ययः क्रियते तदा प्रकृतित्वं तत्र एकदेश एवं तत्र अन्तादिवच् इति सूत्रेण यदा अन्तवद्भावेन ब्रह्मबन्धु इत्यत्र प्रकृतित्वम् आनीयते। अथ च तत्र बंधु उकारे तत्र आदिवद्भावेन तत्र प्रत्ययत्वम् आनीयते, तर्हि उभयोः आश्रयणम् अत्र करणीयं स्यात्। तेन उभयतः आश्रयणे नान्तादिवत् अन्तवद्भावः न भवितुम् अर्हति। तो अन्तवद्भावाभावात् अत्र जस्त्वादेः प्राप्तिरेव नास्ति, फलतः ब्रह्मबन्ध्वा ब्रह्मबन्ध्वै इति सिद्ध्यति। एवम् एतस्य विचारः। किन्तु पुनः तत्र वेतस्वान् इति विषये तत्र शङ्का भवति यद्वेतस्वान् इति रूपसिद्धि कथं स्यात्। वेतस्वान् इति शब्दस्य विषये तत्र पूर्वमेव आगतं, यतोहि अत्र वेतशब्दः वर्तते। वेतशब्दात् अत्र कुमुद नड वेतसेभ्यो डमतु डमतु इति सूत्रेण अत्र वेतस शब्दात् अत्र डमतु प्रत्यये कृते सति वेतस्वान् इति रूपं सिद्ध्यति। अत्रापि मतु टी लोपे कृते स्वादौ पूर्वपदम् अत्र पदसंज्ञायां सकारस्य पदत्वं प्रतिपद्यते, तेन पदान्तताया विधीयमानत्वात् अस्थानिवत्वनिषेधात् तत्र ऋत्वस्य प्रसङ्गः भवति। किन्तु अस्थानिभावस्य निषेधात् अत्र ऋत्वं नैव जायते, एवं रूपेण तत्र विचारः सञ्जातः। एतस्य स्वरूपं कथं स्यात्? तदा उच्यते भाष्यकारः एतस्मिन् विषये वदति
यत पदस्य अंतः पदांतः एवं रूपेण पदांत पदांतस्य पदा पदांत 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 विधि इत्यत्र पदस्य अंतः पदांतः पदांतस्य विधि इति पदांत विधि एवं रूपेण तत्र समासः नास्ति नैवं विज्ञाते पदस्य अंतः पदांतः पदांत विधिं प्रति कथं तर्हि पदे अंतः पदांतः पदे अंतः पदांतः इत्यस्य किं तात्पर्यम् पदे यः अंतः वर्तते स पदांतः अत्र पदे यः अंतः स पदांतः एव रूपेण अत्र वेतस्वान् इत्यत्र यः डमतु प्रत्ययः सः पदसंज्ञकः नास्ति एवं षडिकः इत्यत्रापि इक प्रत्ययः तस्यापि पदसंज्ञा नास्ति इति अत्र तत्र अस्थानिवत्त्वस्य निषेधः एव न भवितुम् अर्हति अत्र अस्थानिवद्भावः अत्र भवितुम् अर्हति इत्यर्थः एवं रूपेण अत्र समाधानं दत्तवान् भाष्यकारः अथवेत्यादिना किञ्चित् अन्यत् उच्यते अथवा यथैव अन्यान्यपि पदकार्याणि उपप्लवन्ते रुत्वं जस्त्वं च एवं इदमपि पदकार्यम् उपप्लोष्यते किं भौ संज्ञानम् तात्पर्यं किं यथा तत्र पदम् उद्दिश्य पदकार्याणि भवन्ति तेषाम् उपप्लवः क्रियते किं भूतं तत्कार्यं यत् पदत्वम् आदाय सूरितरुत्वं भवति जलां जशोन्ति जस्त्वं भवति एवं तत्र पदकार्याणि एवं भूतानां पदकार्याणां तत्र उपप्लवः क्रियते तत्र किं स्यात् भौ संज्ञानां यत्र अचिभं तसौ मत्वर्थे अत्र वेतस्वान् इत्यत्र तसौ मत्वर्थे इत्यनेन भसंज्ञा भवति तेन भसंज्ञया पदत्वस्य बाधात् तत्र सजिसोरित सूत्रेण तत्र रुत्वं न भवति इति सम्बन्धः तेन पदं सत् यद् भौसंज्ञं भवति इति लब्धे पदत्ते तन्निबन्धनत्वरु प्रतिबन्धार्थात्र भौसंज्ञा वर्तते तद्विषयत्वात् अत्र पदान्तविधि इति स्थानिवत्त्वनिषेधात् भत्वात् रुत्वाभावः अत्र सिध्यति एवं रूपेण भाष्यकारः वेतस्वान् इत्यत्र रुत्वाभावं सम्पादितवान् तो इत्थं तत्र पदांत विधि विषय विचार संजाता है यत्र मुख्यतया वेतस्वान् इति प्रयोग ब्रह्मवंद इत्र तत्र दत्ता है तो न पदांत दुर्वचन वरे तो दुर्वचन विषय तो अत्र चिंता नास्ति तो वरे वरे यलोप विधिं प्रति न स्थानिवत् भवति इति उच्यते इति विचार हो वरे यलोप तो वरे परे यलोपिति से तत्रते अपसु याया वरः प्रवेत पिंडान अवर्ण लोप विधिं प्रति स्थानिवस्यात् अत्र याया वरत्र या प्रापणे धातो तस्मात् तत्र यदा अत्र यगन्तात् या धातुः यदा वरच् प्रत्यय भवति तर्हि याया य वर इत्यवस्थायां अतुलोपः इत्यनेन अकारस्य लोपे कृते सति यकारस्य लोपः भवति यकारस्य लोपे कृते सति याया वर इति रूपं जायते अत्र किं स्यात् यः अकारलोपः सञ्जातः तस्य स्थानिभावः चेत् स्यात् तर्हि वरे परे अत्र यकारस्य लोप यकारलोपः न भवितुम् अर्हति अतः वरे तत्र स्थानिभावस्य प्रतिषेधः कथनीयः तेन यदा प्रतिषेधः भवति तर्हि यकारस्य लोपः जायते याया वरः इति रूपं सिध्यति एवं विचारः अत्र एतस्य वर्तते भाष्यकारः एतस्मिन् विषये किञ्चित् विचारयति सः कथयति नैष दोषः नैवं विज्ञाते वरे यलोप विधिं प्रति स्थानिवत् अत्र वरे यलोप विधिं प्रति न तत्र स्थानिभावस्य निषेधः भवति इति एतस्य सूत्रस्य अर्थः नास्ति तु किमस्ति कथं तर्हि वरे अयवलोप विधिं प्रति
अर्थात वर प्रत्यय परे अय लोप विधि प्रति स्थानित भाव से निषेधा भवति। तो प्रश्न भवति किमिदम अय लोप विधि प्रतीति एतस्य किं तात्पर्यं वर्तते। भाष्यकारः तत्र विशदयति अवर्ण लोप विधि प्रति यलोप विधि प्रति यतो यत्र अश्च यश्च इति अयौ अयोः लोपः अयोः लोप विधि इति अयलोप विधि द्वन्द्वान्ते श्रुयमाण पदं प्रत्येकमेव संबध्यते इति यलोप विधेः तत्र यकारेणापि संबंध यकारेणापि संबंध तेन अर्थः भवति तत्र अवर्ण लोप विधि प्रति यवर्ण लोप विधि प्रति एव रूपेण तत्र अर्थ संजायते। तो अनया तत्र यतो यायावर इत्यत्र यदा य घटकस्य अकारस्य लोपः यकारस्य च लोपः भवति। अकारस्य तु लोपः इति सूत्रेण यकारस्य लोपो विवर्वल इति सूत्रेण लोपः भवति। तेन स केवलं यायावरः इत्येव रूपं निष्पद्यते। तेन अत्र अलोपविधिरपि वर्तते यलोपविधिरपि वर्तते अतः साई भाव से निषेध से वर्तते तेन अत्र न कश्चन दोष। अथवा योग विभाग करिष्यते वरे अलोप इति विषये अत्र योग विभाग भवति वरे लुप्तम न स्थाने अर्थात वर प्रत्याहारे परे यस्य लोपः वर प्रत्यये परे यस्य लोपः भवति तस्य स्थाने भाव न भवति इत्यर्थः इति प्रथम भाग वर्तते। द्वितीय वर्तते यलोप विधि प्रति न स्थानिवत एवं अत्र तत्र स्वरूपं जायते। किंतु प्रश्न भवति यतो हि अत्र वरे लुप्तम न स्थानित्वा यत्र कारस्लोप अत्र वर्तते तस्य स्थानभाव से निषेध भवति। यलोप विधि प्रति न स्थानिवत द्वितीय योग वर्तते किंतु एतस्य उदाहरणं किं स्यात्। तदा भाष्यकारः वदति य लोपे किम् उदाहरणम् इति प्रश्नं वदति अनन्तरं समाधानं वदति कण्डूयते अप्रत्ययः कण्डूः इति अर्थात् कण्डूयति य कण्डूयते इति विग्रहे अत्र क्युप् प्रत्ययः भवति अतः लिखितम् अत्र अप्रत्ययः कण्डूयते अप्रत्ययः अप्रत्ययः अर्थात् अविद्यमानः प्रत्ययः यह प्रत्यय न श्रूयते ते भूता प्रत्यय का क्युप प्रत्यय ऐसा सर्वापहार लोप होति। तो क्युप प्रत्यय कृते सति अत्र कंडूय घटका यह अकार है तत्र क्युप परे पूर्व में यकार घटक से अकार से लोपे सति अकार से लोप होति तेन कंडू मात्रम इत्यवशिष्यते तत्र स्वाधिकारी कृते सति कंडूहु इति जायते। अत्र क्यजन्त अत्यतो हि कंडू शब्द अत्र क्यच प्रत्ययान्तः वर्तते अथवा तस्यैव अत्र ग्रहणं भवति कण्डूयते कण्डू इति शब्दः तो आत्मानं कण्डुम् इच्छति इति कण्डूयते य कण्डूयति आत्मा कण्डूयति इति वर्तते अतएव कण्डूयते इति नास्ति कण्डूयति इति तो अत्र आत्मानं कण्डुम् इच्छति इति कण्डूयति कण्डूयति इति कण्डूः एवं रूपेण तत्र स्वरूपम् तो कजन्तात् कि प्रत्ययान्तात् अत्र लोप किन्तु कण्ड्वादिभ्यो य कण्ड्वादिगण पठिता यः कण्डू शब्दः तस्य यगन्तात् तत् कि प्रत्ययः न भवति। अत्र प्रमाणं किं वर्तते यतो हि भाष्यकारः तत्र वदति नैतेभ्यः क्युप् दृश्यते कण्ड्वादिगणविषये तत्र भाष्यकारस्य तत्र उल्लेखः वर्तते एतेभ्यः कौण्डादिगण पठितेभ्यः क्युप प्रत्ययः न कुत्रापि अवलोक्यते अर्थात् तत्र क्युप प्रत्ययान्तस्य कण्ड्वादिगण पठितानां धातोः तत्र प्रयोगः न कुत्रापि दृश्यते एवं रीत्या अत्र विचारतः अतः अत्र कण्डूय कण्डू शब्दः यः क्यच प्रत्ययान्तः तस्यैव अत्र ग्रहणं वर्तते तदेव उदाहरणत्वेन अत्र प्रयुक्तं वर्तते। भाष्यकारः कथयति यह यलोपस्य उदाहरणं यद् दत्तं भवता कण्डूः इति तद् एतत् युक्तसंगतं नास्ति नैतत् युक्तं यतो हि कथं कौ लुप्त
तम न स्थानिवत, अर्थात अत्र क्यू प्रत्यय परे लुप्तम न स्थान, लुप्तम बहुत ही तस्य स्थान भाव न बहुत ही, तरही एतस्य कह प्रयोग स्यात् व्यलोपस्य इति प्रश्न बहुत ही। भाष्यकार तत्र अन्यत् उदाहरणं प्रस्तौति, इदं तरही सौरिवलाका, अत्र सूर्य शब्दात् यदा तत्र अण प्रत्यय क्रियते सूर्यस्य इयम् इति सौरि, सूर्यस्य इयम् इति विग्रहे यदा अण प्रत्यय तत्र आदि वृद्धि कृते सति सौर्य इति रूपं जायते, स्त्रीत्व विक्षामत्र यतो हि अण प्रत्यय ङीप् भवति, तत्र ङीपि इत्यत्र ईकार आवश्यकते सौर्य इ इत्यवस्थायां, अत्र यस्य यकार घटकस्य अकारस्य लोपे यकारस्य च तत्र लोपः भवति तेन अत्र सौरि इति रूपं सिद्ध्यति। अत्र यः अकार लोपः तस्य ईकारे परे यदा स्थानिद्भावः क्रियते तर्हि यकारस्य लोपः न स्यात्, यकारस्य लोपाभावात् अत्र सौरि इति रूपं न स्यात्, तर्हि यलोपं प्रति अत्र स्थानिभावस्य निषेधः जायते, तेन यकारस्य लोपः भवति, यकारस्य लोपे कृते सति अत्र सौरि इति रूपं सिद्ध्यति। भाष्यकारः कथयति एतदपि प्रयोजनं यलोपस्य न भवितुमर्हति, नैतदस्ति उपधात्व विधिं प्रति न स्थानिवत्, अर्थात उपधात्व विधिं प्रति तत्र स्थानित भाव न भवति, तेन अत्रापि उपधाभूतस्य कारस्य लोपस्य प्राप्तिर् जायते, तेन अत्र स्थानित भाव निषेधस्य प्रवृत्ति स्थानित भावस्य प्रवृत्तिर् न भवति, उपधात्व विधिं प्रति न स्थानिवत् इति वार्तिकार्थ एवं तत्र कथय। तर्हि अपरम प्रयोजनम भाष्यकारः प्रस्तौति, इदं तर्हि प्रयोजनम आदित्यः, यतो हि आदित्य शब्दात् तत्र एकं सूत्र दित्यादित्य पदित्रपदार्ण्य सूत्र आदित्य शब्दादिदार्ण्य प्रत्यभूत आदित्य इति जायते, अत्रापि भसंज्ञा जाता है विशेषित अकारस्य लोपे, यकारस्य अकार तत्र यकारस्य चापि लोपे, तत्र आदित्य रूपं भवति, अत्रापि चेत् अकारस्य लुप्तस्य अकारस्य स्थान भाव स्यात् तर्हि अत्र यकारद्वयस्य श्रवणं स्यात्, पूर्वं यः आदित्य घटकः यकारः तस्य लोपः न स्यात्। अत्रापि अत्र सास्य देवता इत्यर्थे अत्र ण्यो प्रत्ययः वर्तते, ततो भावार्थे यतो हि सास्य देवता अदितिः देवता अस्ति, पूर्वं सास्य देवता अणि अरण्य इति अर्थे अत्र ण्यो प्रत्ययः, अन्यत्र आदित्ये भवः आदित्य इति द्वितीयः यः ण्यो प्रत्ययः सः भावार्थे वर्तते, अत्र हलो यमाम्यो लोपः इति सूत्रेण पूर्वस्य यकारस्य तत्र लोपः भवति, एव रूपेण अत्र आदित्य इति शब्दः सिद्ध्यति। तो एतत् प्रयोजनं भवितुमर्हति, भाष्यकारः कथयति एतदपि प्रयोजनं नास्ति, कथं पूर्वत्रासिद्धेन स्थानिवत्, पूर्वत्रासिद्धविषये तत्र अस्थानिद्भावना भवति, अत्र पूर्वत्रासिद्धविषयः वर्तते अतः अत्र स्थानिद्भावस्य निषेधः वर्तते। पुनः भाष्यकार प्रस्तौति इदं तर्हि कंडूति बलगूति, यदुदाहरण पूर्व दत्तम आसीत् तदा उच्यते नैतदस्ति प्रयोजनम कंडूया बलगूया इति भवितव्यम्, एतद् प्रयोजनम नास्ति, तर्हि कंडूत कंडूया बलगूया इति भवति, अर्थात यदा कंडूय तत्र यग प्रत्यान्तात् कंडूय धातु बलगूय धातु तत्र आश्रियते तत्र तु लोपः न भवति, यतो हि क्यु प्रत्ययान्तादेव तत्र भवति, तत्र क्यु प्रत्ययः अत्र तु न भवितुमर्हति, अतएव कंडूतिः तत्र पूर्वं एवमस्ति कंडूतिः बलगूतिः, कंडूति बलगूति अत्र
वस्तुतः अत्र कंडूयते तिच प्रत्यय वर्तते। कंडूयति इति तिच प्रत्यय, तिच प्रत्यय करते केवल ति अवशिष्यते। अत्रापि अकारस्य लोपे कृते सति कंडूति बलगूति हित रूपं सिद्ध्यति। भाष्यकार इति प्रस्तौति यत् कंडूया बलगूया इति भवितव्यो, अर्थात तत्र अप्रत्यय स्यात्। कंडूया तत्र तीन प्रत्यय न स्यात् इत्यर्थः। तरी भाष्यकार कथयति इदं तरी कंडूयते तिस प्रत्यय, ब्राह्मण कंडूति क्षत्रिय कंडूति इति भवति। अत्र ब्राह्मण कंडूति इत्यत्र षष्ठी समास, ब्राह्मण से कंडूति क्षत्रिय से कंडूति रूपेण, अतएव कर्म षष्ठी समास कर्मधारय समास चेत स्वीक्रियते, तरी कंडूति शब्द से पूर्व निपात प्रसंग से आता था षष्ठी समास स्वीकरणीय। इत्थम तत्र यलोप विषये विचारः साम्प्रतं चलत्येव। अग्रे भाष्यकारः कथयति प्रतिषेधे दी स्वर दीर्घ यलोपेषु लोपाजादेशो न स्थानिवत्। भाष्यकारः कथयति, वार्तिककारः पूर्वं प्रस्तौति अनन्तरं भाष्यकारः तस्य व्याख्यानं विदधाति, यत् प्रतिषेधे स्वर दीर्घ यलोपेषु लोपाजादेश, अर्थात लोप स्थानिका यह अजादेश तस्य स्थान विभाव न होती। भाष्यकार तदेव वाक्य में स्पष्ट यति प्रतिषेधे स्वर दीर्घ यलोप विदिशु यह लोपाजादेश तस्य स्थान विभाव न होती इति वक्तव्यम्। अत्र पुत्र कश्चन कथम भूतः दोषः अत्र विचार्यते। स्वर स्वर विषय पूर्व अस्ति, आकर्षिक जिहीर्षक यो ही अन्य आदेश स्थानिवद एव असौ भवति पंचारत्न्य दशारत्न्य। अत्र किमस्ति, अत्र आकर्ष शब्द वर्तते, तो आकर्षाष्ठल इति सूत्रेण आकर्ष शब्दात् ष्ठल प्रत्यय भवति ठकार स्थाने इकादेशे भस्य चकार से लोपे प्रण समय आकर्षिक स्वाधिकरण आकर्षिक हित रूप होती एवं तत्र सन्नन्दात् जिहीर्ष धातो हो जिहीर्षतीति विग्रहे अर्थात हृदय धातो हो सन्नन्दात् हृदय धातो हो तो हर्तुम इच्छति जिहीर्षति जिहीर्षति जिहीर्षकः डौल त्रिचो इति डौल प्रत्यय। अत्र लिथिच इति सूत्रेण उभयत्र लित स्वरस्य प्राप्तिरत्र भवति। अत्र एवं रूपेण अत्र अत्रापि किं स्यात् यो हि अन्य आदेश स्थानिवत् एव असौ भवति, या आदेशात्र का ठक एक रूप एक एकादेश यत्र वर्तते स तस्य स्थानिद्भाव स्यात्। स्थानिद्भावे सत्य अत्र ठ इति रूपं स्यात्, ठ इति रूपं सत्यम् अत्र नहीं तत्र लो यह आदेश तत्र शकार घटक से अकार से लोप है वर्तते तस् स्थानी भाव से आते स्थानी भाव सती तर आकर्षिका जिहीर्षका इति रूप सिद्धि न स्यात्। यो हि अन्य आदेश स्थानिवद एव असौ भवति यथा पंचारत्न्य दशारत्न्य। पंचारत्न्य दशारत्न्य इत्यत्र किमस्ति, अत्र पंचारत्न्य दशारत्न्य इत्यत्र अत्र समासः अत्र वर्तते अधज अत्र पञ्चारत्नि प्रमाणम् अस्य दशारत्नि प्रमाणम् अस्य इति विग्रहे तावत् विचारः भवति। अत्र इगन्त कपाल भगाल इत्यादि सूत्रेण अत्र पूर्वपद प्रकृति स्वरस्य विधानं भवति। अत्र सूत्रस्य स्वरूपं वर्तते इगंत काल कपाल भगाल शरावेशु द्युगौ। अत्र पंचारत्न शब्द दशारत्न शब्द इगंत शब्द वर्तते, अतः अत्र पंचारत्नयः प्रमाणम् अस्य दशारत्नयः प्रमाणम् अस्य इति विग्रहे अत्र समासाधिकारी कृते सति अनेन सूत्रेण तत्र इगंतः तत्र पूर्वपद प्रकृति स्वरः भवति इत्यत्र।
अत्र पूर्वपद प्रकृति स्वर स्थानीवते असौ भवति पंचारत्न्या दशारत्न्या इत्यत्र एवं अत्र रत्न्या अत्र न न इत्यत्र पंचारत्नयः पंचारत्न्या पंचारत्नयः अत्र इगंत पूर्वपद स्वरेण अत्र पूर्वपदम आद्युदात्तं भवति अग्रे तत्र दीर्घ विषय विचार होते दीर्घ विषय प्रतिदीपना प्रतिदीपने इति स्वरूपं वर्तते अत्र प्रतिदीव प्रतिदीवन शब्द है प्रतिदीवा प्रतिदीवानो प्रतिदीवानः प्रतिदीवानं प्रतिदानो प्रतिदीपना एव रूपण भवति अत्र हलिचैत सूत्रेण अत्र उपधा दीर्घा भवति तो अत्रापि यः अलोपो न सूत्रेण वकार घटक अकार से लोप वर्तते तस्य स्थान भावेन अत्र दी घटक से इकार से हलिचैत सूत्रेण दीर्घ न स्यात् तदा दीर्घ तो स्थान भाव से निषेध भवति एवं क्रियोः गिर्योः अत्रापि दोषः वर्तते अत्रापि क्रियोः गिर्योः अत्र दीर्घस्य प्राप्तिः स्यात् तस्य निषेधः अत्र भवति एवं रूपेण अत्र दीर्घविधे उदाहरणत्वम् अनयो सिद्ध्यति या लोपविदेशे ब्राह्मण कण्डूति क्षत्रिय कण्डूति यो हि अस्य यो हि अन्यः आदेशः स्थानीयो देशौ स्थिते वायव्यो त्वर्योः एतस्य विचारस्तु पूर्वं संजातः तस्यैव तत्रापि तस्य कथनं वर्तते वायव्योः अध्वर्योः अत्र लोपे वरुति यकारस्य लोपः अत्र प्राप्नोति कण्डूति इत्यत्र अत्र यत्रापि यलोपः अत्र वर्तते अत्रापि यकारस्य चेत् अगर चेत् अत्र स्थानीयभावः स्यात् तर्हि अत्र दोषः स्यात् क्षत्रिय कण्डूति कण्डूति रूपस्य सिद्धिर् न स्यात् अत्र कण्डूय इति धातोः अत्र तिच् प्रत्ययः वर्तते यथा एतस्य चर्चा पूर्वं सञ्जाता तो एवं रूपेण यः विचारः वर्तते तस्मिन् विषये भाष्यकारः कथयति प्रतिषेधे स्वरदीर्घ्यलोपेषु लोपाजादेशः न स्थानिवत् इति यद् वार्तिकं स्वीक्रियते तर्हि एतत् वार्तिकं विधिवाक्यरूपेण स्वीकरणीयं वा नवा स्वीकरणीयम् इति प्रश्नः भवति अतः भाष्यकारः पृच्छति तत्तर्हि वक्तव्यम् तस्य समाधानं भवति न वक्तव्यम् अर्थात् एतस्य सूत्रस्य आवश्यकता एतस्य वाक्यस्य आवश्यकता नास्ति इहि लोपोऽपि प्रकृतः आदेशोऽपि प्रकृतः अर्थात् प्रकरणप्राप्तः लोपः अपि वर्तते आदेशः अपि वर्तते विधिग्रहणमपि प्रकृतम् अनुवर्तते विधिग्रहणमपि प्रकृतं वर्तते तर्हि दीर्घादयो प्रतिनिर्दिश्यन्ते दीर्घादीनापि प्रतिनिर्देशः भवति तो केवलं तत्र अभिसम्बन्धमात्रं कर्तव्यम् अर्थात् प्रकृतिसूत्रे आदेशोऽपि वर्तते स्थानीयुदादेशः इति आदेशः वर्तते विधिग्रहणमपि वर्तते विधिग्रहणम् अपि प्रकृतम् अनुवर्तते अचा प्रश्न पूर्विधो इति सूत्रा तत्र विधिग्रहणम् अपि अनुवर्तते और दीर्घादेव प्रतिनिर्दिश्यन्ते अर्थात सूत्रे एव सन्ति न पदान द्विवचन वरे विलोप स्वर सवर्ण सवर्ण स्वर दीर्घजश्चर विधिषु दीर्घादीनाम अपि तत्र उल्लेखः वर्तते तो केवलं करणीयं किम् अत्र वर्तते केवलं तत्र अविसम्बन्ध मात्रं कर्तव्यं तेषां सम्बन्धः करणीयः कथं भूतः सम्बन्धः करणीयः स्वर दीर्घ या लोप विधिषु लोपाजादेशो न स्थानीवत एवं रूपेण संबंधाचे क्रियते तस्य अर्थस्य लाभ स्वयमेव भवति तदर्थं किमपि भिन्नं वाक्यम् अत्र न स्वीकरणीयम् अनेन ज्ञायते अग्रेपि तत्र विचारः भवति आन पूर्वेण सन्निविष्टानां यथेष्टं संबंधः शक्यते कर्तुं न चैतान्य आन पूर्वेण सन्निविष्टानि अर्थात आनपूर्वेण सन्निविष्टानामेव यथाश्चेत्तुं संबंधा कर्तुं शक्यते
एतानि यानि सन्ति दीर्घादीनि तानि अनुपूर्वेण सन्निविष्टानि न सन्ति अतः एतेषाम् अविसंबन्धः न कर्तुं शक्यते इति प्रश्नः भवति। अनुपूर्वेण इत्यत्र पदार्थानां तत्र समन्वयागमात् यथा लोप लोप लोपः यत्र यः शब्देन सम्बन्धः सकृत् श्रुतः वर्तते द्विधा चास्य उपयोगः दृश्यते एवं स्वर दीर्घ यलोपाश्च इति विक्षिप्ता ते कथम तेषां समुच्चयः भवितुम् अर्हति इति प्रश्नः। एतस्मिन् विषये भाष्यकारः समाददाति अनानुपूर्वेणापि सन्निविष्टानां यथेष्टम् असम्बन्धः भवति। अनुपूर्वेण यदा क्रमशः सन्निविष्टानामेव अभिसम्बन्धः भवति एवं तु न व्युत्क्रमेणापि स्थितानां सम्बन्धः भवितुम् अर्हति। कथं यदा तत्र लोके उदाहरणं वर्तते अनड्वाहम् उदाहार्यात्वं हरसि शिरसा कुम्भं भगिनि साचीनम् अधिधावन्तं मद्राक्षी। वस्तुतः एतत् सम्पूर्णं वाक्यं भवति यत् उदहारी हे उदहारी भगिनी त्वं शिरसा कुंभम हरसि साचीनम अविधावंतम अनड्वाहम अद्राक्षी इति एतस्य रूपं वर्तते। अर्थात कश्चन कामपि स्त्रीं पृच्छति यत् हे भगिनी कथं भूतासा भगिनी वर्तते उदहारी तत्र जल जलाहरणं विदति विदधति वर्तते सा अतएव उदहारी भगिनी त्वं कुंभम शिरसा हरसि हरसि नाम पहसि अर्थात घटे तत्र घटम तत्र शिरसि घटम आदाय तत्र विचरति चलति तत्र साचीनम अभिधावन्तम् साचीनानां कुटिलतया अभिधावन्तम् कुटिलं धावन्तम् वक्रतया धावन्तम् अनड्वाहम् वृषभम् अद्राक्षी। अत्र तस्य यथेष्टं विसंबन्धः भवति उदहारी भगिनी या त्वं कुम्भम् हरसि शिरसा अनड्वाहम् साचीनम् अभिधावन्तम् द्राक्षी एवं रूपेण स्वयमेव तत्र अन्वयः जायते। तदर्थम् एवं नास्ति येषां तत्र सम्यक्तया प्रयुक्तानामेव तत्र अभिसम्बन्धः भवितुमर्हति विक्रमेण प्रयुक्तानाम् सम्बन्धः भवितुमर्हति इति कृत्वा तादृशम् उदाहरणं भाष्यकारेण अत्र प्रदत्तं तेन अत्र दोषः नास्ति। एवं रूपेण समाधानं सम्यक्तया भगवता भाष्यकारेण अत्र प्रदत्तं तेन प्रतिषेधे स्वरदीर्घलोपेषु लोपाजादेषु न स्थानिवत् इति पृथक् वार्तिकस्य कथनस्य आवश्यकता नास्ति इति प्रतीयते। अग्रे तावत् विचारः भवति क्विलुगुपधात्वचं परनिर्ह्रासकृत्वेषु उपसंख्यानम् अर्थात् क्वि लुक् विषये उपधात्वविषये चङ् विषये परनिर्ह्रासविषये कुत्व विषये एतेषु विषयेषु तत्र उपसंख्यानं कर्तव्यम्। अत्र एतेषां समेषाम् उदाहरणमपि सम्यक्तया भाष्यकारेण प्रतीयते। क्वौ किम् उदाहरणम् अर्थात् क्वि प्रत्ययस्य उदाहरणं किं स्यात् कण्डूयतेः अप्रत्ययः कण्डूः यथा पूर्वमेव उक्तम् अत्र कण्डूयतेः अत्र कण्डूय धातु यः तत्र नाम धातुः भवति स क्यच् प्रत्ययान्तः अत्रैव क्रियते तेन कण्डूयते इति कण्डूः। अत्र क्वि प्रत्ययः क्वि प्रत्यये सति अत्र यकारघटकस्य अकारस्य लोपः पुनः यकारस्य लोपः कण्डु इति भवति ऋत्वविसर्गस्य कण्डु इति सिद्ध्यति। अत्र भाष्यकारः कथयति कण्डुः इति क्वि प्रत्ययस्य उदाहरणं न भवितुमर्हति नैतदस्ति यलोपविधिं प्रति न स्थानिवत् यत्र यलोपविधिं प्रति यत्र स्थानिवत् न भवति यदा स्थानिभवत् न भवति तर्हि यलोपस्य प्राप्तिरेव न स्यात् तत्र एतत् उदाहरणं नोचितं वर्तते। तर्हि उच्यते अपरः प्रयोगः वर्तते पिपठीः इति पठितुम् इच्छति पिपीठिषति पिपीठसीति पिपीठीः अत्र क्यु प्रत्ययः वर्तते अतः क्यु प्रत्यये कृते अत्र रेफान्तत्वात् अत्र रो रूपधाय दीर्घ इत्यनेन दीर्घः भवति तेन पिपीठीः इति।
तो नहीं तदस्ति दीर्घ विधि प्रति न स्थानिवत, अत्र दीर्घ विधि प्रति अस्थानिवत न भवति। अतः दीर्घ विधे एतद् उदाहरण वर्तते, यलो विषय इदम उदाहरण अनुभूतम् इत्यर्थः। अतः नैत तस्ति प्रयोग सिद्ध्यति। इदम तरी लावयते लौ पावयते पौ, लूय छेदने धातु वर्तते, लूय छादने धातु तत्र णिच प्रत्यय गुणे वृद्धौ सत्याम आवादेशे लावयो लावि पावि इति भवति। तो लावि पावि स्वाद धातो अत्र यदा क्युप प्रत्यय क्रियते सर्वापहार लोपः लोपः तेन णे लोपे सति अत्र लौ इति पौ इति स्वरूपं तस्य भवति। तो लौ पौ इति यद् रूपं वर्तते तत् एतस्य यलोपस्य भवितुम् अर्हति एवं रूपेण अत्र विचारः संजातः। भाष्यकार कथयति नई तदस्ति अकृत्वा वृद्ध्यादेशोणि लोपः, अर्थात लौपो इति भवत्येव नहि, अर्थात वृद्ध्यावादेशो अकृत्वा पूर्वणि लोपः भवति। प्रत्ययलक्षणेन वृद्धिर्भविष्यति, अत प्रत्ययलोप प्रत्ययलक्षणे वृद्धिर्भविष्यति, अतः एतद् उदाहरणं भवितुम् अर्हति। अर्थात अत्र वृद्धेरभावत्वं यत् कल्पते तत् अत्र स्थाने भावेन अत्र यदा णित्वम् आनीयते तदा अत्र वृद्धि स्यात्, तो अत्र वृद्धि न भविष्यति। कथम तत्र अत्रापि तत्र स्थानिवद् भावस्य निषेधः स्यात्, तत्र स्थानिभावस्य निषेधाय निषेधः न भवेत् इति कृत्वा एतद् उदाहरणं भवितुम् अर्हति। किन्तु अत्रापि उच्यते अत्र एतत् प्रयोजनं नास्ति, अत्र वृद्धिः प्रत्ययलोप प्रत्ययलक्षणेन तत्र णित्वम् आदाय अत्र वृद्धि कर्तुं शक्यते। तर्हि इदं तर्हि प्रयोजनं लवम आचष्टे लवयति, तो लवम आचष्टे लवयति अत्र लव इति अत्रापि प्रत्यय कृते सति लवम पवम आचष्टे अत्र लव भवति स्यात्। स्थानिभावात् रणेः ऊठ न प्राप्नोति, स्थानिभावात् रणेः ऊठ न प्राप्नोति, कौलुप्तम न स्थानिवत इति भवति। तो इत्थम विचार अत्र संजाता, अर्थात एतद् उदाहरणं भवितुम् अर्हति। परंतु प्रश्न भवति एमपि न सिद्ध्यति, कथम क्वौणि लोपः णौ अकार लोपः, अर्थात किप् प्रत्यय परे णेर लोपः भवति, अणि प्रत्यय णिच प्रत्यय परे वकार लोपः भवति, तक अकार लोपः भवति, तस्य स्थानिभावात् अत्र ऊठ न भविष्यति, अतः अत्र दोषः नास्ति। भाष्यकारः कथयति यत् नैष दोष नैव विज्ञाते कौ लुप्तं न स्थानिवत्, किं तर्हि कौ विधिं प्रति न स्थानिवत् इति विचारः वर्तते। इत्थम् अनेके विचाराः अधुना यावत् सञ्जाताः, तत्र अग्रे लुकि विषये उदाहरणं भाष्यकारः प्रस्तौति। लुकि किम् उदाहरणं वर्तते, यतोहि क्युप् प्रत्यय विषये अधुना तत्र विचारः आसीत्, अधुना लुक विषये बिम्बं बदरम्। अत्र बिम्ब बदरी शब्दाभ्यां कीशान्ताभ्यां अनुदात्तादेश इति अत्र अय प्रत्ययः भवति, तस्य लुक भवति, लुक् तद्धित लुक् इति सूत्रेण अत्र ङीष् प्रत्ययः तस्यापि लुक् भवति, एवं रेण बिम्ब बदरम् अत्र जायते। तो अत्र स्थानिभावात् यस्येति लोपः प्राप्नोति तस्य प्रतिषेधः वक्तव्यः, इत्थं लुकः उदाहरणम् अत्र वर्तते। भाष्यकारः कथयति एतद् उदाहरणं न भवितुं भवति पुंवद्भावेनापि एतसिद्धम्, अर्थात् अत्र पुंवद्भावेनापि तथा भवितुम् अर्हति, लुकः आवश्यकता नास्ति। पुनः उच्यते इदं तर्हि आमलकम् इति, आमलकम् अत्र अत्र आमलकम् इति उदाहरणं स्यात्, अर्थात् वृद्धत्वात् मैटः विधानात् भत्वाभावः आमलकम् इत्यत्र दोषः उच्यते। भाष्यकारः कथयति एतदपि नास्ति, वक्षत्येतत् फले लुग् वचनानर्थक्यं प्रकृत्यन्तरत्वात्, फलविषये
लुगवचनम तत्र अनर्थकम भवती यतो हि प्रकृत्यंतरात् भिन्ना प्रकृतिर्चार्यते। अतः अयम अत्रापि न कश्चन दोष। अग्रे भाष्यकार तत्र अन्यत् समाधान प्रस्तौति इदं तर्हि पञ्चभिः पट्टुभिः कृतः पञ्चपटुः दशपटुः। अत्रापि ङीषा अत्र लोकः भवति लुक्तस्य ङीषा लुग् वर्तते तो अत्रापि तत्र दोषः स्यात्। यतो हि अत्र अंतरंगाना विधि बहिरंगो लुग् बाधते इति यणादेशः पूर्वं न प्रवर्तेत तर्हि अत्र दोषः भवति। परतः अत्र लुकः एतत् उदाहरणं भवितुम् अर्हति। एवं रूपेण अत्र विचारः संजातः ग्रेपि अयं विचारः भूयान वर्तते कृत्वा समयस्य तत्र आधिक्यात् अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।